कालाय च नमः कात्याय च गह्वरेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पादुं सव्याय च रजस्याय च नमः शुष्याय च हरिष्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसज्जाय च नमोपगुणमानाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो बहिर्केभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निरहतेभ्यो नमः विभक्तेभ्यः ते अन्धदस्पदे दरिद्रन्नीललोहिता एषां पुरुषाणामेषां पशूनामाधर्मो एषां किञ्चना ममतो या ते रुद्रशिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तवदेकपद्यने क्षयद्देयाय प्रभरामहे मतिम् यथा यज्जमसद्विपदे चतुष्पदे विश्वं वृक्षं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनोमयस्पृधिक्षयद्देयाय नमसा विधेमते। आरात्ते गोघ्न उत पूरुषिघ्ने क्षयद्वीराय नमस्ते अस्तु रक्षा च नो अधिकरेव भूयथा च नः यच्छद्विवरः तदैयुवानं मृदन्न भीममुपहस्नमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यं ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्गुणस्य संमतिरघायोः अवक्षिरा मघवद्भ्यस्तनुष्वमेघ्वस्तोकाय तनयाय मृडया शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निराय सत्यं वसान आचरपिनाकं विध्वजागरी विगिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं ताः सहस्राणि सहस्रधा बाहुवोत्तव हेतयः तासामीशानो भगवः पराचीनामुखा पृथे सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या तेषां सहस्रयोजने वधन्वानि तन्मते अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवार्षिकन्था आर्षवा अधः क्षमाचराः नीलग्रीवार्षिकन्थादिवगुं रुद्रा उपश्रिताः ते वृक्षेषु सस्किञ्जरा नीलग्रीवा विलोहिताः ते भूतानामधिपतयो विशिखातः कवर्दिनः ये अन्येषु विविद्यन्ते पात्रेषु विवतो जनान् ये पथां पथिरक्षय ऐलभृदायव्यूढः ते तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोगिने वधन्वानि तन्मते नमो रुद्रेभ्यो ये पृथिव्यान्येऽन्तरिक्षे ये दिव्येषामन्नं वातो वरिषमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेशेर्दशो देशेर्दशोद्भास्तेभ्यो नमस्ते नो मृडयन्तु ते विष्मायश्च नाध्येष्ठितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्।